येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। वयम् आरम्भं कुर्मः। किमः संख्यापरिमाणे डति च इति सूत्रं चलति। तद् समाप्तम् इति मन्ये। क्षेपे तु न। का संख्या एषा ते कति? तत्र कियान् यान् इत्यादि किमः संख्यापरिमाणे डति च तद् अभवत् चाद्वतुप् तस्य च वस्य खः स्यात् का संख्या येषां ते इति कति। कति इत्यपि रूपं भवति, कियन्तः इत्यपि रूपं भवति। तत्र क्षेपे तु न का संख्या एषा दशानाम् इति। यत्र क्षेपः भवति तत्र नित्यबहुवचनान्तशब्दः एषः। यत्र आक्षेपार्थकवाक्यानि भवन्ति तत्र तु न भवति। यदा उदाहरणं येषां दशानां का संख्या येषां दशानां तत्र न भवति। कति संख्या येषां दशानाम् इति तु न भवति। किमर्थम् इत्युक्ते तत्र आक्षेपः अस्ति। एतेषां गणना एव न करणीया इत्यर्थे अस्ति सा प्रयोगः। तत्र आक्षेपः क्षेपः अस्ति। क्षेपः इति निन्दा अस्ति। निन्दा अस्ति इति कृत्वा किमः क्षेपार्थकत्वे डतिः न भवति इति। का संख्या येषां दशानां दशवराः परिषद् इत्यत्र तत्र मनोरमायां तस्मिन् विषये उक्तमस्ति। इदानीं वयं 1843 संख्यायाः अवयवे तयप् इति अग्रिमं सूत्रम्। संख्यायाः अवयवे तयप्। संख्यायाः अवयवे तयप् इति त्रिपदं सूत्रं तदस्य इति अनुवर्तते। तत्र संख्यायाः अवयवे इत्यर्थः तत्र किम् उक्तम्? द्वित्र्यादिसंख्याकाः अवयवाः तद् पूर्वमस्ति। एतत् पञ्च अवयवाः अस्य इति पञ्चतयम् इति अस्ति। द्वित्रि सूत्रार्थं पश्यतु। अत्र मनोरमायाम् अस्ति द्वित्र्यादिसंख्याका अवयवाः अस्य अवयविनः इति विग्रहे
अवयवीभूतसंख्यावाचिनः प्रथमान्तात् अस्य अवयविनः इत्यत्र तयप् इत्यर्थः। तत्र अत्र द्वित्र्यादिसङ्ख्याकाः इति वदन्ति। इत्युक्ते सूत्रे उक्त यदा पारिभाषिकसङ्ख्याग्रहणम् अत्र न करणीयम् इत्यर्थः। द्वित्र्यादिसङ्ख्याकाः अवयवाः इति बुद्ध्याचार्यः उक्तवान्। किमर्थं? तत्र तस्य आशयः संख्यावाचकशब्दाः यत्र भवन्ति तत्र अवयवार्थः अवयवार्थे वर्तमाने प्रथमासमर्थ संख्यावाचकप्रातिपदिकात् षष्ट्यर्थे तयप् प्रत्ययः भवति इत्यर्थः। तयप् अवयवं दर्शयति। तत्र यदा यदा उदाहरणं पञ्चतयं दारु इति उदाहरणमस्ति। तत्र एवमस्ति, तस्य यदा परिमाणं दर्शयति पञ्च अवयवः पञ्चभागः इत्यर्थे पञ्चतय इति शब्दः भवति। पञ्च अवयवाः अस्य इत्यर्थे पञ्चतय इति शब्दः। पञ्चतयं दारु, 5 हिस्से वाला इत्यर्थे हिस्सा इत्यर्थे पञ्च अवयवाः। तस्मिन् अर्थे संख्यायाः अवयवे तयप्, संख्या अवयवार्थे तयप् प्रत्ययः भवति इति तत्र पञ्चतय इति। यदा वयं वदामः न द्वयं त्रयम् इत्यादि वयं वदामः खलु, तस्मिन् अर्थे पञ्चतयम् इत्यर्थः। द्वयमस्ति, त्रयमस्ति, द्वितयमस्ति, त्रितयमस्ति इत्यादि प्रयोगाः भवन्ति। तद्वद् पञ्चतयम् इति प्रयोगः। द्वयम् इत्युक्ते तद् संख्या अवयवमेव दर्शयति खलु, एकस्य अवयवं दर्शयति, द्वयमस्ति तत्र इति एवं अवयवं दर्शयति। न नेत्रद्वयमिति वयं वदामः, नेत्रद्वयमिति अवयवं दर्शयति। तत्र नेत्रस्य अवयवद्वयमस्ति तत्र इति तथा। पञ्च अवयवाः अस्य पञ्चतयं तत्र दारु इत्यर्थः। संख्यायाः अवयवे तयप् इति अस्ति तत्र। तावदेव वक्तव्यमस्ति। पञ्चशब्दात् पञ्चन् इति शब्दः, पञ्चन् शब्दात् तयप् भवति, नकारस्य लोपः भवति। पञ्चतय पुनः किं भवति, नपुंसकलिङ्गे प्रथमा एकवचने पञ्चतयम् इति रूपं भवति इति पञ्चशब्दे। द्वित्रिशब्दानां तयस्य अयच वा इति। तत्र किं भवति, द्वित्रिभ्याम् इति द्वि इति संख्यावाचकशब्दः, त्रि इति संख्यावाचकशब्दः। एताभ्यां किं भवति, द्वित्रिभ्यां परस्य तयपः अयच् वा स्यात् इत्यर्थः। पश्यतु, द्विशब्दः त्रिशब्दः, तस्मात् ताभ्यां परस्य तयप् इत्यस्य स्थाने अयच् आदेशः विकल्पेन भवति इत्यर्थः। तयप् इति प्रत्ययः भवति, तस्य तयपः स्थाने अयच् आदेशः भवति। अयच् आदेशः भवति। अयच् आदेशः भवति। तर्हि कथं भवति, तत्र पश्यतु, द्वयं द्वितयम् इति रूपं भवति। द्वयं कारण द्वि इति शब्दः, द्वि इति शब्दात् पूर्वोक्तसूत्रेण तयप् प्रत्ययः भवति। तयप् प्रत्ययः भवति संख्याया अवयवे तयप् इति। तर्हि द्वि तयप् भवति। तस्य स्थाने अयच् आदेशः भवति। तर्हि द्वि अय यस्यति च इति सूत्रेण इकारलोपः। तर्हि द्व अय द्वय।
सुप्रत्यय अमादेशे पूर्वरूपे द्वयम् इति रूपम्। द्वितयम् इति अग्रिमं रूपं। द्वितयम् द्वितयम् तत्तय प्रत्यय अयच विकल्पेन आदेशः भवति। अयचः आदेशः वैकल्पिकः। तेन कारणेन यदि अयच आदेशः न भवति तर्हि तयप्। तयप् भवति। तर्हि एतत् सर्वं प्रसिद्धं रूपं। वयं बहुवारम् एतत् रूपं वयं दृष्टवन्तः। द्वयम् इति, त्रितयं, द्वयम्, एते प्रत्ययाः बहु स्मरणीयाः प्रत्ययाः। कारणम् एतत् बहु अत्यन्त प्रयोगे बहुवारं वयम् एतेषां शब्दानां प्रयोगं कुर्मः। द्वयं, द्वितयं, तर्हि द्वयं, तर्हि द्वितयम् इति तयप्। एवमेवं त्रिशब्दात् तयप् भवति। तयप् इत्यस्य विकल्पेन अयजादेशः भवति चेत् त्रयम् इति रूपं। त्रि अय अकारलोपे इकारलोपे त्र अय त्रय सुप्रत्ययमादेशे त्रयम्। यदि अयजादेशः न भवति तर्हि त्रितयम् तयप् त्रितयम् इति भवति। उपादुदात्तो नित्यम् इति अग्रिमं सूत्रम्। उपादुदात्तो नित्यम्। उभशब्दः उभात् उदात्तः नित्यं तस्यायच् इति अनुवर्तते, तदस्य अनुवर्तते। उपशब्दात् तयप् आदेशः भवति। तयपः आदेशः एच् स्यात्। उपशब्दात् किं भवति? तयप् प्रत्ययः भवति। तस्मिन् स्थाने किं भवति? अयच् आदेशः स्यात्। स च उदात्तः। तस्य उदात्तसंज्ञा अपि अस्ति। उपशब्दात् तयप्। तत्र कथं भवति? उभौ अवयवौ अस्य इत्यर्थे, उभौ अवयवौ अस्य इत्यर्थे उभ तयप्, उभ तयप्, उभौ अवयवौ अस्य। एतस्मिन् विषये किञ्चित् विवादः अस्ति। भाष्यकारः साक्षात् एतस्य आयच् इति आदेशमेव अङ्गीकरोति, परन्तु एषः सिद्धान्तकौमुदीकारः उपशब्दात् तयप् प्रत्ययं कृत्वा पुनः तस्य उपरि आदेशः अयच् आदेशः इति क्रियते। एतस्मिन् विषये मतद्वयमस्ति। सिद्धान्तकौमुदीकारस्य पक्षे तयप् प्रत्ययः अस्ति। तयप् प्रत्ययानन्तरं तस्य अयच् आदेशः भवति। उभशब्दः अपि संख्यावाचकः एकया दृष्ट्या। किमर्थं? तत्र द्वौ इत्यर्थे उभौ इति शब्दस्य प्रयोगः। तर्हि तस्य अर्थः तु संख्या अस्ति। तेन कारणेन तयप् भवितुमर्हति, परन्तु भाष्यकारः एतत् न अङ्गीकरोति। भाष्यकारस्य दृष्ट्या तु एतत् तथा नास्ति। अत्र अयच् प्रत्यये एव विधीयते, न तु तयप् आदेशः इति स्थानिवसूत्रभाष्ये स्पष्टम् इति मनोरमा। पश्यन्तु, अत्र अयच् प्रत्यय एव विधीयते, न तु तयपः आदेशः इति स्थानिवसूत्रे भाष्ये स्पष्टम्। तयपः आदेशः इति मूलं तु वार्तिकानुरोधेन, कुत्रचित् वार्तिकमस्ति, तस्य आधारेण
तत्र एवं विवृतमस्ति इति तस्य आशयः। तत्र उदात्तसंज्ञापि विधीयते। अस्तु। तर्हि अस्तु तथा एवम् अस्ति उभशब्दात् यदा पक्षद्वयमस्ति यदा अयच् इति स्वीकुर्मः रूपं तु समानमेव भवति, रूपे तु भेदः नास्ति, रूपं तु समानम्। उभा इति वदति चेत् तत्र उभा अय तयप् भवति चेत् तस्य स्थाने अय आदेशः उभा अय यस्येति च इति अकारलोपः उभ अय उभय तस्मात् सुप्रत्यय अमादेशे पूर्वरूपे उभयम् इति रूपं भवति। उभयम् उभयम् इति रूपं भवति। एतावत्पर्यन्तं तत् प्रकरणम् इदानीं समाप्तं। पाञ्चमिकप्रकरणम् इति यदुच्यते पाञ्चमिकप्रकरणम् अत्र समाप्तम् इति पाञ्चमिकाः। तदनन्तरं पुनः अग्रिमं प्रकरणम् अस्ति अथ तद्धिते मत्वर्थीयप्रकरणम्। इदानीम् एतदपि अहं प्रसिद्धं प्रकरणम् अस्ति मत्वर्थीयप्रकरणं। तद् वयम् आरम्भं कुर्मः इदानीं मत्वर्थीयप्रकरणम्। तत्र प्रथमं सूत्रं तदस्मिन् अधिगमिति दशान्ताड्डः। अत्र अधिकतया आरम्भे बहुषु सूत्रेषु संख्यावाचकशब्दाः भवन्ति। तदस्मिन् अधिगमिति तत्र तदस्मिन् अधिगम् इत्यर्थे यस्य शब्दस्य अन्ते दशशब्दः अस्ति दशान्ताड्डः दशान्तशब्दः दश इति संख्यावाचकशब्दः यस्य अन्ते भवति तस्मात् डक् प्रत्ययः भवति। कस्मिन् अर्थे तद् अस्मिन् अधिगमस्ति इति। कस्मिन्नपि गणे यदा शतं वा भवतु सहस्रं वा भवतु तस्य पुनः ततोपि एकादश अधिगमस्ति इति चिन्तयतु। तर्हि एकादशं शतम् एकादश अधिक इत्यर्थे भवति। एकादश अधिक शतम् इत्यर्थे एकादशं शतम् इति तत्र प्रयोगः भवति। तत्र सहस्र शब्देन सह एवम् एतस्य योगः भवति। तदेव तदस्मिन् अधिगम् इति दशान्तात् डः इति तत्र अस्ति। तत् अस्मिन् अधिकम् इति दशान्तात् डः इति पदच्छेदः। एकादश अधिकाः अस्मिन् इति एकादशम् इति तत्र उदाहरणं दत्तमस्ति। तत्र तद् अधिकमस्मिन् इति विग्रहे मनोरमायाम् अस्ति प्रथमान्तात् दशन् शब्दात् समासात् अस्मिन् इत्यर्थे डप् प्रत्ययः स्यात् इत्यर्थः। पश्यतु तदधिकमस्मिन् कस्मिन्नपि गणे तदस्य गणः वा भवतु शते वा भवतु सहस्रे वा भवतु ततोपि तदधिकमस्ति इत्यर्थे। अर्थात् प्लस् शतं प्लस् अथवा सहस्रं प्लस् इत्यर्थे तदधिकमस्मिन् इति विग्रहे प्रथमान्तात् दशन् शब्दान्तात् यत्र दशशब्दः अन्ते भवति तस्मात् किं भवति समासात् अस्मिन् अर्थे प्रथमान्तात् दशन् शब्दात् समासात् अस्मिन् इति अर्थे डप् प्रत्ययः स्यात्। तत्र प्रत्ययविधौ तदन्तविधिप्रतिषेधात् अन्तग्रहणं कृतम्। तदस्मिन् अधिगमिति दशान्त इति अन्तग्रहणं किमर्थम् इति चेत् तस्य उत्तरमुक्तं प्रत्ययविधौ तदन्तविधिः नास्ति इति नियमः अस्ति खलु। तद् नियमेन अत्र दशान्तशब्दात् प्रत्ययः न भवति। तेन कारणेन अत्र विशेषतया अत्र अन्तशब्दस्य ग्रहणं कृतम् इति सूत्रे। सूत्रे अन्तशब्दस्य ग्रहणस्य प्रयोजनम् उच्यते।
प्रत्ययविधौ तदन्तविधिप्रतिषेधात् अन्तग्रहणम्। अस्तु, तर्हि तत्र एवमस्ति, तत्र उदाहरणमस्ति एकादश अधिकाः अस्मिन् इति एकादशं। तत्र एकवार्तिकमपि अस्ति, शतसहस्रयोरेव इष्यते इति। शतसहस्रयोरेव इष्यते इति वार्तिकम्। तस्य आशयः नाम शत अनन्तरं सहस्र शब्दादेव एकादश संख्या वा एतादृशी अन्या संख्या वा गृह्यते इत्यर्थः। अन्येषु तथा न भवति इति। तेन किं भवति इति पश्यतु। पश्यतु, अत्र एकादश अधिकाः अस्मिन् इति एकादशं। प्रथमं तद्रूपं पश्यामः, तदनन्तरम् अनन्तरम् अग्रिमं पश्यामः। यदा पश्यतु, एकशत एकादश 111 अथवा एकसहस्र एकादश 1011 इति अर्थे किं भवति? एकादश अधिकाः अस्मिन् इत्यर्थे एकादशन् इति शब्दात् डप् प्रत्ययः भवति। एकादशं शतम्, एकादशं सहस्रम् इति प्रयोगः भवति। एकादशं शतम् इत्युक्ते 1100 एवम् अर्थः न भवति। एकादशं शतम् इत्युक्ते 111 ऐसे अर्थ लेना है। एकादशं शतम् इत्युक्ते अन्यथा तदर्थमेव विशेषसूत्रमस्ति। एकादशं शतम्, अन्यथा एकादशशतमेव भवति। एकादशाधिकशतम् इति भवति। इत्युक्ते न यदा 1100 तु भिन्नं भवति, तद् एकादशशतं भवति, एकदा भवति। एकादशं शतं न भवति, एकादशशतं भवति, मिलित्वा भवति। तर्हि 1100 एकादशं शतम् इति करोति चेत् किम् अर्थः, कः अर्थः भवति? 111 इति अर्थः भवति। इति किञ्चित् भिन्नमस्ति। एकादशं सहस्रम्, तर्हि एकादश शब्दात् एकादशन् इति शब्दात् डप् प्रत्ययः। टिलोपः, टेः डप् प्रत्ययः अस्ति खलु, डित्वसामर्थ्यात् टेः लोपः। तर्हि एकादश आ, एकादश सुप्रत्ययमादेशे पूर्वरूपे एकादशम्। तत्र पश्यतु, शतसहस्रयोरेव इष्यते, अन्यत्र न भवति। एकादश अधिकाः अस्यां विंशतौ तथा प्रयोगः न भवति। एकादश अधिकाः इत्येव भवति, एकादशं विंशति इति प्रयोगः न भवति। अर्थात् 20 + 11 31 इति प्रयोगे एकादशं विंशति इति प्रयोगः न भवति। तथा नास्ति। केवलं शतस्य परिमाणे सहस्रस्य संख्याविषये एव अयं नियमः अस्ति, अन्यत्र नास्ति। एकादश अधिकाः अस्यां विंशतौ इति। प्रकृतिप्रत्ययार्थयोः समानजातीयत्वमेव इष्यते। तत्र एवमस्ति, प्रकृतिप्रत्ययार्थयोः समानजातीयत्वमेव इष्यते इति। तत्र उभयोरपि समानजातीयता आवश्यकी अस्ति। प्रकृतिप्रत्ययार्थयोः समानजातीयता इति अर्थात् तत्र प्रकृतिप्रत्ययः इदानीं तत्र तदस्मिन् अधिकम् इति यदा उदाहरणेन स्पष्टं भवति। 11 मासाः अधिकाः अस्मिन् सुवर्णशते।
सुवर्णशतस्य गणः तत्र 11 मासाः अधिकाः सन्ति तत्र 11 इति कर्तुं न शक्यते किमर्थं तत्र प्रकृतिप्रत्ययभेदः अस्ति तत्र डप् प्रत्ययः तु सुवर्णं दर्शयति तत्र द्वयोः मध्ये भेदः अस्ति खलु तत्र 11 अधिकम् इति भवति 11 अधिकं 100 इति भवति चेत् तत्र सुवर्णशतम् अस्ति अधिकं यदस्ति तद् माषः अस्ति तर्हि एतयोः समानजातीयत्वं नास्ति यत्र तादृश समानजातीयत्वं नास्ति तत्र अयं नियमः न प्रवर्तते तेन कारणेन तथा वक्तुम् 11 सुवर्णशतम् इति प्रयोगः न भवति 11 मासाः सन्ति 11 मासाः सन्ति तर्हि ड इति प्रत्ययः तु किं दर्शयति तत्र तत्र सुवर्णं दर्शयति 11 मासाः इति अस्ति तत्र द्वयोः मध्ये भेदः अस्ति 11 इति मासः अनन्तरं 100 इति सुवर्णं तर्हि एतयोः द्वयोः मध्ये समानजातीयत्वं नास्ति इति कृत्वा तत्र तु डप् प्रत्ययः न भवति अर्थात् अयं डप् प्रत्ययः यत्र समानजातीयत्वं भवति तत्रैव भवति अन्यत्र न भवति इति आशयः तस्मादेव न इह 11 मासाः अधिकाः अस्मिन् सुवर्णशते इति तत्र अस्मिन् उपश्लिष्टा वा इत्यर्थः भवति अर्थात् तत्र सुवर्णशतमस्ति सुवर्णशतमस्ति पञ्चमासाः अपि तत्र केनापि प्रकारेण कदाचित् मासाः यत्र स्थापिताः तत्र रहस्यरूपेण सुवर्णशतं स्थापितं स्यात् तर्हि यदा निष्कासितं सुवर्णनाणकानि 11 मासाः अपि तत्र उपश्लिष्टाः स्युः माने चिपक गया होगा उपश्लिष्टाः स्युः तर्हि 11 अधिक सुवर्णशतम् इति प्रयोगः भवति तर्हि तत्र तु किं न भवति तत्र तु अयं डप् प्रत्ययः न भवति कारणं तद् भिन्नभिन्नजाति सुवर्णजाति भिन्ना अस्ति माषजाति भिन्ना अस्ति तेन कारणेन तत्र डप् प्रत्ययः न भवति इति तस्य आशयः अग्रिमं सूत्रं शतन्तविंशतेश्च इति अग्रिमं सूत्रम् शतन्तविंशतेश्च शतन्तविंशतेश्च इति अग्रिमं सूत्रम् तर्हि तत्र किं भवति शतन्तविंशतेश्च इत्यत्र डः स्यात् उक्ते अर्थे शतन्तविंशतेश्च शतन्तविंशतेः च तदस्मिन् अधिकम् इति अनुवर्तते डः इति अनुवर्तते तद्धिताः न्यायप्रातिपदिकात् इत्यादि सर्वम् अनुवर्तते तर्हि शतन्त इति 20 30 40 इत्यादि शब्दाः संख्यावाचक शब्दाः शतन्ताः 20 तु 20 एव शतन्त इत्युक्ते 20 उपरि 30 40 50 इत्यादि इति तावत् पर्यन्तं तर्हि शतन्त अनन्तरं 20 एतेभ्यः अपि एवमेव पूर्वोक्तार्थे तदस्मिन् अधिकम् इत्यर्थे शतन्तशब्देभ्यः शतन्तसंख्यावाचक 20 च डः स्यात् इत्यर्थः डः दशान्तत्वात् अभावात् तत्र उदाहरणं पश्यतु 30 अधिका अस्मिन् इति 30 शतं 130 इत्यर्थे 30 शतं 30 अधिका अस्मिन् इति 30 शतं शतन्तस्य उदाहरणं 30 इति शब्दात् डप् प्रत्ययः 30 इति शब्दात् डप् प्रत्ययः
डः स्यात् अस्तु 30 प्लस डम ड तर्हि ड प्रत्ययस्य डकारलोपे 30 आ टिलोपे 30 आ 30 सुप्रत्ययमादेशे पूर्वरूपे 30 इति भवति 30 इति भवति रैट एवं 20 शब्दादपि एवमेव भवति 20 इति शब्दादपि एवमेव डप् प्रत्यये एवमेव रूपं भवति अग्रिमं सूत्रं संख्यायाः गुणस्य निमाने मयट् भिन्न संख्यावाचक शब्दाः भवन्ति तत्र एते सर्वे वस्तुतः प्रयुक्ताः वयम् अस्माकं प्रयोगे एते सर्वे शब्दाः सन्ति तेन कारणेन केवलं नियमः द्रष्टव्यः संख्यायाः गुणस्य निमाने मयट् संख्यायाः गुणस्य निमाने मयट् इति तत्र एवमस्ति गुणः नाम भागः गुणस्य इत्युक्ते भागस्य निमानं निमीयते क्रियते अनेन इति निमानं मूल्यद्रव्यम् इत्यर्थः निमानं मूल्यद्रव्यरूपेण अरे बार्टर सिस्टम भवति खलु बार्टर सिस्टम मध्ये कथं भवति भवतः 1 किलो स्वर्णं ददाति चेत् अहम् 1 किलो कार्पासं ददामि इति तु न भवति न किलो परिमाणेन तत् न भवति खलु तत्र भेदः भवति खलु तत्र वस्तुनः मूल्यानुसारम् अत्र वर्धनं भवति खलु यदा 1 ग्राम सुवर्णमस्ति तर्हि अत्र तद् 10 किलो अथवा 10 किलो रजतं स्यात् तस्य भिन्नम् एवं तस्य निमानं भिन्नं भवति मूल्यद्रव्यं भिन्नं भवति तर्हि तदनुसारं यत्र भवति तत्र मयट् प्रत्ययः भवति इति तत्र दर्शयति तत्र एवमस्ति पश्यतु भागस्य मूल्ये वर्तमानात् प्रथमान्तात् संख्यावाचिनः षष्ट्यर्थे मयट् स्यात् इत्यर्थः भागस्य मूल्ये वर्तमानात् प्रथमान्तात् संख्यावाचिनः षष्ट्यर्थे मयट् स्यात् भागस्य मूल्ये तत्र किमस्ति यदा उदाहरणात् वदामः यवानां 2 भागौ निमानम् अस्य उदश्वित् भागस्य द्विमयम् उदश्वित् यवानाम् इति अस्ति द्विमयम् उदश्वित् यवानाम् इति अस्ति कथमस्ति इति क्रयमूल्यम् इति वदति तत् क्रयमूल्यम् इति निमानमिति क्रयमूल्यम् इदानीं क्रयमूल्यं कथमस्ति इदानीं क्रयमूल्यम् इति नोट् द्वारा भवति अस्माकं करेन्सी अस्ति इदानीं क्रयमूल्यं पुरातनकाले करेन्सी इति क्रयमूल्यं नासीत् बार्टर् इति परस्पर वस्तु यदा ददाति स्म तर्हि तत्र किं भवति तत्र तस्य आशयः नाम एवमस्ति तत्र यदा इदानीं पश्यामः उदश्वित् इत्युक्ते तक्रम् इत्यर्थः उदश्वित् इत्युक्ते तक्रम् तर्हि यदा एक ग्लास एक लिटर् उदश्वित् तक्रं तस्य मूल्यं कियत् भवति 2 लिटर् तस्य डबल यवः इति अस्ति तदेव द्विमयम् उदश्वित् यवानां तस्य मूल्यं क्रयमूल्यम् एवमस्ति तुम्हारे पास भवतां हस्ते एक बकरा अस्ति तर्हि मम 10 कुक्कुटाः तस्य क्रयमूल्यं
एक अजः तस्य कृते 10 कुक्कुटाः क्रयमूल्यं करोति अर्थात् 1 लिटर् उतश्वित् तस्य कृते लिटर् द्वयं किं यवः इति क्रयमूल्यं तदाधारेण क्रयविक्रयणं चलति तर्हि तत्र निमानमिति क्रयमूल्यम् इति उच्यते तर्हि यत्र क्रयमूल्यं दर्शयति निमाने अर्थे भागस्य मूल्ये वर्तमानात् प्रथमान्तात् संख्यावाचिनः षष्ट्यर्थे मयट् प्रत्ययः स्यात् इति तत्र पश्यतु यवानां दो भागौ निमानम् अस्य षष्ट्यर्थः अस्ति यवानां दो भागौ क्रयमूल्यम् अस्य उदश्वित् भागस्य एतावत् भागः एतावत् उदश्वित् तस्य कृते एतावत् यवः इति यत्र दर्शयति तत्र तत्र संख्याशब्दात् संख्यायाः किं भवति मयट् प्रत्ययः भवति मयट् प्रत्ययः भवति मयट् मयट् प्रत्ययः भवति तर्हि कथं भवति द्वि इति शब्दः भवति द्वि इति शब्दात् किं भवति मयट् इति प्रत्ययः भवति अत्र द्विमयम् उदश्वित् यवानाम् इत्यत्र द्वि शब्दात् मयट् इति प्रत्ययः द्विमयट् इति द्विमयम् इति भवति गुणस्य इति किं तत्र गुणस्य इति किमर्थम् इत्युक्ते तत्र द्वौ व्रीहि यवौ निमानम् अस्य उदश्विनः इति तत्र गुणः नास्ति तत्र किमस्ति द्वौ व्रीहि यवौ तस्य प्रत्युदाहरणमस्ति गुणः नाम भागः भागार्थः भवति अत्र भागार्थः नास्ति किमर्थं गुणः भागः इति अहं पूर्वम् उक्तवान् गुणः भागः अंशः यत्र गुणस्य इति एतेन कारणेन तत्र द्रव्यस्य मूल्यमिति तत्र न भवति तत्र द्वौ व्रीहियवौ निमानम् अस्य उदश्विनः इति तत्र किमस्ति तत्र मयट् न भवति किमर्थमिति तत्र गुणः नास्ति तत्र भागार्थकत्वं नास्ति एतस्य एतावन् भागः इति अर्थः तत्र नास्ति तत्र स्पष्टम् उक्तं द्वौ व्रीहियवौ निमानम् अस्य उदश्विनः इति तत्र एवं भागार्थः नास्ति अंशार्थः नास्ति इति पुनः निमाने किम् अर्थात् क्रयमूल्यम् इति अत्रापि मूल्यद्रव्यं तथा नास्ति द्वौ गुणौ क्षीरस्य एकः तैलस्य द्विगुणं क्षीरं पच्यते तैलेन तत्र एवम् अस्ति तत्र प्रत्युदाहरणेपि किमस्ति तत्र किं वदामः वयं निमानार्थः यत्र भवति निमानः नाम क्रयमूल्यं निमाने क्रयमूल्यं यत्र क्रयमूल्यार्थः नास्ति तत्रापि किं न भवति तत्र द्वौ तत्रापि तत्र पश्यतु न तद् वाक्यं पश्यतु एकवारं द्वौ गुणौ क्षीरस्य एकः तैलस्य द्विगुणं क्षीरं पच्यते तैलेन इत्यर्थः तस्य द्विगुणं क्षीरं पच्यते तैलेन इत्युक्ते तस्य आशयः नाम किमस्ति यावद् तैलं करोति उष्णं करोति तथापेक्षया तस्मिन् स्थाने द्विगुणं दुग्धं तत्र पच्यते इति तस्य आशयः यदा इत्युक्ते भवन्तः 1 किलो तैलं उष्णीकर्तुं यः समयः भवति अथवा यदा आवश्यकं भवति एनर्जि तावत् सन्दर्भे भवतां किं भवति तस्य द्विगुणं दुग्धं भवन्तः एतत् कर्तुं शक्नुवन्ति इति उष्णं कर्तुं शक्नोति इति आशयः
परन्तु तत्र क्रयमूल्यं वा तादृशविषयः अत्र उल्लेखः नास्ति। क्रयमूल्यं विषयः नास्ति, अत्र भागमूल्यविषयः नास्ति इति कृत्वा ततः वस्तुतः द्विशब्दाद् मयट् प्रत्ययः न भवति इति आशयः। अस्तु, पूरणप्रत्ययान्तविषयाः। पूरणप्रत्ययान्तविषयाः इदानीं तस्य पूरणे डडट् पश्यतु। इदानीं पूर्वम् एकादशं शतमिति आसीत्, अन्यत्र एकादशः इति प्रयोगः भवति। पश्यतु, एकादशानां पूरणः एकादशः, तस्य पूरणे डट् डट् प्रत्ययः भवति। डट् डट् प्रत्ययः टकारस्य संज्ञा डकारस्य संज्ञा अ इति अवशिष्यते। तस्य पूरणे डट्, तस्य पूरणे डट् इत्युक्ते किं भवति? संख्यायाः अवयवे तयप् इति सूत्रात् संख्यायाः इति अनुवर्तते। पूरणार्थक षष्ठी समर्थ संख्यावाची प्रातिपदिकात् डट् प्रत्ययः स्यात् इत्यर्थः। पूरणार्थकः, पूरणार्थ शब्दं भवन्तः जानन्ति। प्रथमः, द्वितीया, तृतीया इत्यादि एते सर्वे पूरणप्रत्ययान्तः। द्वितीया तीय तीयस्सु ङित्सु वा इत्यादि सूत्र वार्तिकम् इत्यादिकं भवन्तः स्मरन्ति। तर्हि पूरणप्रत्ययः पश्यतु, पञ्चानां पूरणः इति भवति। पञ्च तत्र न क्षम्यताम्, एतस्य एकादशानां पूरणः, एकादशानां पूरणः इति तत्र एकादशन् इति शब्दः। एकादशानाम्, एकादश इत्युक्ते यदा वयम् अन्यभाषया वदामः चेत् 11वा 11वा, तर्हि तस्मिन् अर्थे एकादशः इति प्रयोगः। पूरणमस्ति खलु, तत्र 1 2 3 प्रथमः, द्वितीयः, तृतीयः, चतुर्थः, पञ्चमः, दशमः, एकादशः इति। तत्र एकादश शब्दात् किं भवति? तत्र किं भवति? डट् प्रत्ययः भवति। डट् प्रत्ययः भवति। तर्हि एकादशः, एकादशानां पूरणः। पूरणमिति 1 2 3 4 इति गणनां करोति। 11th 11th इत्यर्थे, 11वा इत्यर्थे एकादशः। एकादशः बालकः आगच्छतु इत्युक्ते एक ग्रुप् मध्ये 20 बालकाः तिष्ठन्ति। ततः एकादशः आगच्छतु इत्युक्ते तद् लाइन मध्ये एकादश 11वां लड़का जो है उनको आना है इति अर्थः भवति। तस्य तदेव पूर्णार्थः इति उच्यते। एकादशः, एकादशन् इति शब्दः, एकादशन् शब्दात् डट् प्रत्ययः, डट् प्रत्ययः डट् प्रत्ययः, डट् प्रत्यये किं भवति? उक्तप्रकारेण सर्वं भवति। एकादश ड, एकादश आ, तत्र डट् अस्ति इति कृत्वा टिलोपः भवति। डित्व सामर्थ्यात् टिलोपः। एकादश आ एकादश, सुप्रत्ययरुत्वे विसर्गे एकादशः इति भवति। नान्ताद् असंख्यातेः मट्, मट् इत्यस्य स्थाने मट् इति एतद् भवति। किं भवति? आगमः भवति। मट् आगमविधायकं सूत्रमेतत्। नान्तात् असंख्यातेः मट्, तत्र एवमस्ति, डटः मटागमः स्यात् इति। यत्र संख्यावाची शब्दः, परन्तु तस्य संख्यार्थः न भवति, पञ्चमः इति तादृशार्थे भवति। यत्र पूर्णार्थः यत्र भवति तत्र तस्य पूरणे डट् इत्यस्य स्थाने तत्र डटः डट् इत्यस्य किं भवति? मट् इति आगमः भवति इत्यर्थः। तत्र डटः मटागमः स्यात्। नान्तात्, नान्तात् इति नकारान्तात् इति, नकारान्तात् शब्दात् इत्यर्थः। तर्हि कथं भवति?
पञ्चन् इति शब्दः पञ्चन् पञ्चानां पूरणः पञ्चानां पूरणः इत्यर्थः पञ्चानां पूरणः इति अर्थे तत्र किं भवति तत्र आदौ संख्या नास्ति तत्र पश्यतु असंख्यादिशब्दः द्रष्टव्यः अस्ति यदा आदौ अपरसंख्या नास्ति केवलम् एका एव संख्या भवति यदा एकादशन् इति स्वीकुर्मः तत्र किमस्ति तत्र नान्तः शब्दः अस्ति नान्तसंख्या अस्ति परन्तु तत्र किमस्ति तत्र दशन् इति पूर्वं पुनः संख्या एका अस्ति तदा तद् न भवेत् तदर्थमेव असंख्यादि इति शब्दस्य प्रयोगः कृतः असंख्या आदि यदि संख्या आदि भवति चेत् एकादश शब्दादपि एकादशमः इति प्रयोगः भवति एकादशमः इति प्रयोगः भवति तदा न भवेत् तदर्थं नान्ताद् असंख्यातेः इति प्रयोगः दत्तः डटः मटागमः स्यात् पञ्चानां पूरणः इति शब्दः पञ्चन् इति शब्दाद् डट् पञ्चन् इति शब्दाद् डट् तर्हि पञ्च पञ्चन् आ तस्य पुनः मट् मटागमः म तर्हि किं भवति म इति भवति अन्य सर्व इत्संज्ञालोपः तर्हि पञ्चन् आ पुनः तस्य मटागमः तर्हि पञ्चन् म आ पञ्चन् म आ म इत्युक्ते मटागमः तत्र टकारस्य संज्ञालोपः अकारस्यापि उच्चारणार्थत्वलोपः तर्हि किं भवति पञ्चन् म आ नकारस्य लोपः तर्हि पञ्च म आ पञ्चम इति शब्दः पञ्चमः पञ्चमः इति शब्दः भवति पञ्चानां पूरणः पञ्चमः इति शब्दः भवति पञ्चानां पूरणः पञ्चमः इति शब्दः भवति तत्र नान्ताद् इति किमर्थम् उक्तं तत्र विंशः इति प्रत्युदाहरणं विंशति इति शब्दः नान्तः नास्ति आदौ असंख्या अस्ति असंख्यादि अस्ति चेदपि परन्तु नान्तः नास्ति इति कृत्वा तस्मात् मटागमः न भवति डटागमः भूत्वा विंशः इति रूपं भवति असंख्यादेः किम् इति प्रश्नः पृष्टः पूर्वमुक्तं मया तस्य प्रत्युदाहरणमस्ति एकादशः सा संख्यादि अस्ति नान्तः अस्ति शब्दः मूलशब्दः एकादशन् नान्तत्वमस्ति तत्र नकारान्तत्वमस्ति एकादशन् परन्तु तस्य किं न भवेत् ततः मट्टागमः न स्यात् तदर्थमेव सूत्रे असंख्यातेः इति तत्र तु सा संख्यादि अस्ति अर्थात् तत्र दशन् इति नान्तशब्दः तस्य पूर्वतनसंख्यावाचकशब्दः अस्ति एकः तेन कारणेन तत्र किं न भवेत् ततः अपि मट्टागमः न स्यात् इति षट् कति कतिपय चतुरां धुक् धुक् आगम विधायकं सूत्रं धुक् इति आगमः भवति डट् परे धुक् आगमः धुक् न धुक् आगमः भवति तर्हि तत्र षड् अरे भवन्तः जानन्ति भो षष्ठः इति रूपं कथं भवति षष्ठः इति रूपं धुक् आगमः भवति षड् इति षष् इति मूलशब्दः अस्ति खलु तत्र षड् कथितः इति प्रयोगः अस्ति षड् कति कतिपय चतुर एतेभ्यः शब्देभ्यः किं भवति एतेभ्यः शब्देभ्यः धुक् आगमः भवति येषां धुकागमः स्यात् डटि डट् आगमः स्यात् कुत्र डट् प्रत्यये भवति धुकागमः स्यात् पश्यतु षण्णां पूरणः षष्ठः इति स्पष्टः सूत्रार्थः स्पष्टः येषाम् इत्युक्ते षड् कति कतिपय चतुर एतेभ्यः डट् प्रत्यये परे किं भवति थुक् आगमः स्यात् ध इति अवशिष्यते गकारस्य ककारस्य इत्संज्ञालोपः भवति उकारस्यापि इत्संज्ञालोपः भवति थ इति अवशिष्यते तर्हि अग्रिमं तत्र कथं भवति षड् षष् इति भवति षष्
प्रातिपदिकं शश् अस्ति शश् डट् शश् आ तस्य धुकागमः उकारककारयोः लोपः थ तर्हि किं भवति शश् शश् थ आ इति भवति शश् ध आ इति भवति शश् ध आ ष्टुत्वं भवति ठकारस्य ष्टुत्वं भवति सकारस्य ष्टुत्वं भवति चेत् षकारस्य स्थाने किं भवति ढ ढ भवति तर्हि षष्ठ षष्ठ आ षष्ठ ष्टुनाष्टुः षष्ठ इति रूपं भवति तदेव तत्र किं रूपं भवति षण्णां पूरणः षष्ठः इति रूपं भवति एवमेवं कतीनां पूरणः कथित कतीनां पूरणः इति कथमः इति वयं पृच्छामः न तस्मिन् अर्थे कथितः इति शब्दः कथितः कौन सा इत्यर्थे कथितः इति प्रयोगः कथितः अस्ति कथितः कथितः इति तत्र विशेषणशब्दः तेन सह कमपि विशेषशब्दं वयं योजयितुं शक्नुमः तर्हि कतिपयशब्दात् कथं डट् भवति कतिपयशब्दः अत्र दत्तः अस्ति डट् एव भवितुं नार्हति कारण कतिपयशब्दः संख्यावाची नास्ति कतिपयशब्दः डायरेक्ट् संख्यावाची नास्ति तर्हि कथं ततः डट् भवति डट् भवति चेदेव दुःखागमः भवति इति प्रश्ने सति आचार्यः वदति आचार्यस्य कतिपयशब्दस्य अत्र अस्मिन् सूत्रे योजनं ज्ञापकमस्ति यदि कतिपयशब्दः अत्र योजितः दुःखागमः भवति इति आचार्यः वदति यदि डट्टागमः न भवति डट् प्रत्ययः न भवति तर्हि दुःखागमः न भवति तर्हि एतस्य योजनं व्यर्थम् एतस्य शब्दस्य योजनम् अस्मिन् सूत्रे व्यर्थं तर्हि व्यर्थं तद् ज्ञापयति किं भवति कतिपयशब्दस्य असङ्ख्यात्वेपि तस्य संख्यावाचकत्वं नास्ति चेदपि अत एव ज्ञापकात् डट् अर्थात् तत्र ज्ञापकमस्ति एतत् एतेन ज्ञाप्यते कतिपयशब्दात् डट् प्रत्ययः भवति यदि न भवति चेत् अस्मिन् सूत्रे कतिपयशब्दस्य प्रयोगेन कोऽपि लाभः नास्ति व्यर्थं व्यर्थं तद् ज्ञापकं व्यर्थं तद् व्यर्थो भूत्वा ज्ञापकं भवति कथं किं ज्ञापयति कतिपयशब्दात् डट् प्रत्ययः स्यात् डट् प्रत्ययः स्यात् कतिपयतः इति रूपं भवति कतिपयतः चतुरशब्दात् चतुर्थः चतुरशब्दात् चतुर्थः एतस्मिन् विषये एकं वार्तिकमपि तत्र उक्तं चतुरः च यताओ आद्यक्षरस्य लोपश्च एकं वार्तिकं वार्तिके किं वदति वार्तिककारस्य किं मतमस्ति वार्तिककारस्य मतम् एवमस्ति तत्र चतुर शब्दात् चकारस्य लोपः भवति प्रथमाक्षरस्य इति एकः नियमः द्वितीयं तु चतुरशब्दात् अस्मिन् अर्थे छ प्रत्ययः अपि भवति यत् प्रत्ययः अपि भवति प्रत्ययद्वयं भवति छ प्रत्ययः भवति चेत् इ आदेशः भवति एतत् बहु किमपि नास्ति भो
भवन्तः जानन्ति तुरीयः इति शब्दः अस्ति। तुरीयः इति शब्दः, तुरीयः इति शब्दः वयं तुरीयमिति वयं जानीमः। चतुर्थम् इत्यर्थे तुरीयशब्दस्य प्रयोगः वेदान्तशास्त्रेषु सर्वदा उच्यते। तुरीयशब्दः तत्र भवति। तत्र जाग्रत् स्वप्न सुषुप्ति तुरीय इत्यादि अवस्था विषये सर्वं तत्र तुरीयशब्दस्य प्रयोगः भवति। तत्र पश्यतु चतुर इति शब्दः, चतुरशब्दात् च प्रत्ययः, च प्रत्ययस्य इ आदेशः, चतुर इय प्रथमवर्णस्य लोपः, आद्यक्षरस्य लोपः इत्युक्ते चकारस्य लोपः, तर्हि तुर इय तुरीय इति शब्दः भवति। तुरीयः चतुर्शब्दात् निष्पन्नः शब्दः, चतुर्थ इत्यर्थे प्रयोगः भवति। चौथा अथवा चतुर्णां पूरणः इत्यर्थे तुरीयः। तुरीयः शब्दः मानवाः वदन्ति इति पराप्रत्यक् परा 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 मध्यम परा परा पश्यन्ति मध्यमा वैखरी इत्यत्रापि तुरीयं वाक् तुरीया वाक् इति वदति, इत्युक्ते वैखरी, वैखरी इत्यर्थे तुरीय शब्दस्य प्रयोगः। अस्तु, तुरीयः तुर्यः इति यत् प्रत्ययः भवति चेत् एवमेवं तुरय तुर्य तुर्यः इति भवति। चकारस्य अत्र वयं पठामः इदानीं।